अथ रक्षामन्त्रः सुलेन पाहि नो देवी पाहि खड्गेन चाम्बिके कण्ठास्वनेन नः पाहि चापज्ञानिःस्वनेन च चा। प्राच्यां रक्षप्रतीच्यां च च चण्डिके रक्षदक्षिणे ब्राह्मणेनात्मशूलस्य उतरस्यां तथेश्वरी सौम्यानि यानि रूपाणि त्रिलोक्ये विचरन्ति ते यानि चात्यर्थघोराणि ते रक्षासंस्तथा भुवं खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके संगीनी ते रक्ष्मान् सर्वतः अथ रक्षामन्त्रः रक्षा सुलेन पाहि नो देवी पाहि खड्गेन चाम्बिके घण्टास्वनेन नः पाहि चापज्ञानिःस्वनेन च चा। प्राच्यां रक्षप्रतीच्यां च चण्डिके रक्षदक्षिणे ब्राह्मणेनात्मशूलस्य उतरस्यां तथेश्वरि सौम्यानि यानि रूपाणि त्रिलोक्ये विचरन्ति ते यानि चात्यर्थघोराणि ते रक्षास्मंस्तथा भुवं खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके करपल्लवसङ्गिनि ते रक्ष्मान् सर्वतः अथ रक्षामन्त्रः रक्षा सुलेन पाहि नो देवी पाहि खड्गेन चाम्बिके घण्टास्वनेन नः पाहि चापज्यानिः स्वनेन च चाप प्राच्यां रक्षप्रतीच्यां च चण्डिके रक्षदक्षिणे ब्राह्मणे नात्मसूरस्य उतरस्यां तथेश्वरि सौम्यानि यानि रूपाणि त्रिलोक्ये विचरन्ति ते यानि चात्यर्थघोराणि ते रक्षास्मंस्तथा भुवम् खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके करपल्लवसङ्गिनि ते रक्ष्मान् सर्वतः अथ रक्षामन्त्रः शूलेन पाहि नो देवि पाहि खड्गेन चाम्बिके घण्टास्वनेन नः पाहि चापज्यानि हिस्वनेन च चा, प्राच्यां रक्षप्रतीच्यां च चण्डिके रक्षदक्षिणे ब्राह्मणेनात्मशूरस्य उतरस्यां तथेश्वरी सौम्यानि यानि रूपाणि त्रिलोक्येऽपि ते यानि चात्यर्थघोराणि ते रक्षास्मंस्तथा भुवं खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके करपल्लवसङ्गिनि ते रक्ष्मान् सर्वतः अथ रक्षामन्त्रः रक्षा शूलेन पाहि नो देवी पाहि खड्गेन चाम्बिके कण्ठास्वनेन नः पाहि चापज्यानिःस्वनेन च चा, प्राच्यां रक्षप्रतीच्यां च चण्डिके रक्षदक्षिणे ब्राह्मणेनात्मशूरस्य उतरस्यां तथेश्वरी सौम्यानि यानि रूपाणि त्रिलोक्ये विचरन्ति ते यानि चात्यर्थघोराणि ते रक्षास्मंस्तथा भुवं खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके संगीनी ते रक्ष्मान् सर्वतः अथ रक्षामन्त्रः रक्षा सुलेन नो देवी पाहि खड्गेन चाम्बिके कण्ठास्वनेन नः पाहि चापद्यानिःस्वनेन च चा, प्राच्यां रक्षप्रतीच्यां च चण्डिके रक्षदक्षिणे ब्राह्मणेनात्मसूरस्य उतरस्यां तथेश्वरी सौम्यानि यानि रूपाणि त्रिलोक्ये विचरन्ति ते यानि चात्यर्थघोराणि ते रक्षास्मंस्तथा भुवं खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके संगीनी ते रक्ष्मान् रक्षसर्वतः अथ रक्षामन्त्रः लेन पाहि नो पाहि खड्गेन चाम्बिके कण्ठास्वनेन नह पाहि चापज्यानिःस्वनेन च चंडिके रक्षप्रतीच्यां च चण्डिके रक्षदक्षिणे ब्राह्मणेनात्मशूलस्य उतरस्यां उतर तथेश्वरी सौम्यानि यानि रूपाणि त्रिलोक्ये विचरन्ति ते यानि चात्यर्थघोराणि ते रक्षासंस्तथा भुवं खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके करपल्लवसङ्गिनि ते रक्ष्मान् सर्वतः अथ रक्षामन्त्रः सुलेन पाहि नो देवी पाहि खड्गेन चाम्बिके कण्टास्वनेन नः पाहि चापज्यानिःस्वनेन च चा। प्राच्यां रक्षप्रतीच्यां च चण्डिके रक्षदक्षिणे ब्राह्मणेनात्मसूरस्य उतरस्यां तथेश्वरी सौम्यानि यानि रूपाणि त्रिलोक्ये विचरन्ति ते यानि चात्यर्थघोराणि ते रक्षास्मंस्तथा भुवं खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके करपल्लवसङ्गिनि ते रक्ष्मान् सर्वतः अथ रक्षामन्त्रः रक्षा सुलेन पाहि नो देवी पाहि खड्गेन चाम्बिके घण्टास्वनेन नः पाहि चापज्ञानिःस्वनेन च चा। प्राच्यां रक्षप्रतीच्यां च कण्डिके रक्षदक्षिणे ब्राह्मणेनात्मशूलस्य उतरस्यां तथेश्वरि सौम्यानि यानि रूपाणि त्रिलोक्ये विचरन्ति ते यानि चात्यर्थघोराणि ते रक्षास्मंस्तथा भुवं खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके करपल्लवसङ्गिनि ते रक्ष्मान् सर्वतः अथ रक्षामन्त्रः रक्षा सुलेन पाहि नो देवी पाहि खड्गेन चाम्बिके घण्टास्वनेन नः पाहि चापज्ञानिः स्वनेन च प्राच्यां रक्षप्रतीच्यां च चण्डिके रक्षदक्षिणे ब्राह्मणे नात्मशूरस्य उतरस्यां तथेश्वरि सौम्यानि यानि रूपाणि त्रिलोक्ये विचरन्ति ते यानि चात्यर्थघोराणि ते रक्षास्मंस्तथा भुवम् खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके करपल्लवसङ्गिनि ते रक्ष्मान् रक्ष सर्वतः